संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने जान लिया कि त्वा प्रत्यांत के पहले द्वितीय विभक्ति होती है। इस पाठ में हम एक और संदर्भ जानेंगे जिसमें द्वितीय विभक्ति का प्रयोग होता है। नमस्कारः। नमस्कारः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। त्वा प्रत्ययान्तात् पूर्वं द्वितीया विभक्तिः भवति इति वयं पूर्वतन पाठे ज्ञातवन्तः। इदानीं तस्य पुनस्स्मरणं कुर्मः। यथा बालकः विद्यालयं गत्वा पाठं पठति, शिक्षकः विद्यालयं गत्वा पाठं पाठयति, पिता कार्यालयं गत्वा कार्यं करोति, माता पाकं कृत्वा परिवेशयति। एतादृशानि वाक्यानि वदन्ति। भवती वदतु। सः साधून् दृष्ट्वा सन्तुष्टः अभवत्। मम पिता वस्त्राणि क्रीत्वा गृहम् आगच्छति। कर्मकरी वस्त्राणि क्षालयित्वा शोषयति। जनाः क्रीडालून् दृष्ट्वा आनन्दम् अनुभवन्ति। सा पुस्तकानि पठित्वा आगतवती। वेणीः रचयित्वा अनुजानाम् अलङ्कारं करोमि। अहं क्षीरं पीत्वा निद्रां करोमि। समीचीनम्। सीता हस्तपादं क्षालयित्वा भोजनं करोति। अहं गृहकार्याणि कृत्वा शालां गच्छामि। अहं प्रश्नान् पृष्ट्वा उत्तरं जानामि। भवान् वदतु। रावणः बाहून् दर्शयित्वा अट्टहासं कृतवान्। सेवकः कार्यं कृत्वा गृहं गच्छति। रावणस्य मस्तकानि दृष्ट्वा कपयः भीताः। उत्तमम्। अहं शब्दकोशं पठित्वा शब्दं जानामि। अहं भ्रातरं पृष्ट्वा उत्तरं वदामि। अहं श्लोकं पठित्वा क्रीडामि। रामः पाठं लिखित्वा क्रीडति। उत्तमम्। अहं क्षीरं पीत्वा गच्छामि। माता शिशून् पोषयित्वा सन्तुष्टा भवति। वत्स, दुग्धं पीतवान् वा? नैव अम्ब, तत्रैव अस्ति दुग्धं। तर्हि दुग्धं पीत्वा लिखतु। तातः स्नानं कृत्वा उपहारं स्वीकरोति। तावता भवतः स्नानार्थमपि जलम् उष्णं भवति। तथैव करोमि अम्ब। तातः शीघ्रं स्नानं कृत्वा कुत्र गच्छति? अद्य रामनगरे सङ्गीतकार्यक्रमः अस्ति इति। तथा शीघ्रं स्नात्वा देवां पूजित्वा उपहारं स्वीकृत्य कार्यक्रमार्थं गच्छति। अम्ब, तर्हि विद्यालयतः सायं अहमपि विलम्बेन आगच्छामि। मित्रस्य जन्मदिनोत्सवः अस्ति, अतः विद्यालयतः मित्रस्य गृहं गत्वा क्रीडित्वा नृत्याभ्यासकक्ष्यामपि गत्वा गृहम् आगच्छामि। अस्तु, अहं देवालयं गत्वा मम सखीं मिलित्वा सम्भाषणं कृत्वा आगच्छामि। एवमेव तुमुन् प्रत्ययान्तात् पूर्वम् अपि द्वितीया विभक्तिः भवति। तानि रूपाणि भवन्तः जानन्ति एव। इदानीं कानिचन वाक्यानि वदन्ति वा? अस्तु, भवान् वदतु। अहं पाठं पठितुं विद्यालयं गच्छामि। वार्तां श्रोतुं दूरदर्शनं पश्यामि। रामः क्रीडितुं क्रीडाङ्गणं गच्छति। उत्तमम्। समयं द्रष्टुं घटिं पश्यामि। अहं विद्याभ्यासं कर्तुं शालां गच्छामि। अहं शालां गन्तुम् इच्छामि। मम पिता कार्यं कर्तुं ग्रामं गच्छति। समीचीनम्। अहं सम्यक् लेखितुं प्रयत्नं करोमि। अहं पठितुं ग्रन्थालयं गच्छामि। अहं दन्तधावनं कर्तुं दन्तकोर्चं स्वीकरोमि। भवती वदतु। अहं नृत्यं कर्तुम् इच्छामि।
अहं चाकलेहम् आनेतुम् आपणं गच्छामि। छात्रः तस्य गुरुं सेवितुम् इच्छति। उत्तमम्। किमपि कार्यं कर्तुम् उत्साहः आवश्यकः। सः नदीं द्रष्टुं नदीतीरं गच्छति। सीता पद्यं गातुम् इच्छति। अहं वस्त्रं क्रेतुम् आपणं गच्छामि। समीचीनम्। माता गृहकार्यं कर्तुम् इष्टवती। सः शस्त्राभ्यासं कर्तुं गुरुसमीपं गतवान्। कमला गृहकार्यं कर्तुं न इच्छति। उत्तमम्। इदानीम् अहं तुमुन् प्रत्यययुक्तानि कानिचन वाक्यानि लिखामि। सः पाठं पठितुं विद्यालयं गच्छति। सा मालां क्रेतुं आपणं गच्छति। रामः लेखं लेखितुं लेखनीं आनयति। अत्र प्रथमवाक्ये तुमुन्नन्तं पदं किम्? द्वितीयवाक्ये तृतीयवाक्ये अत्र तुमुन्नन्त पदात् पूर्वं का विभक्तिः अस्ति? यथा पाठं पठितुं। द्वितीयवाक्ये तृतीयवाक्ये अतः तुमुन्नन्त पदात् पूर्वं द्वितीया विभक्तिः भवति। यथा सः पाठं पठितुं विद्यालयं गच्छति। कृष्णः ग्रन्थं नेतुं ग्रन्थालयं गच्छति। इदानीम् एतानि वाक्यानि पठन्तु। तथैव कृष्णः ग्रन्थं नेतुं ग्रन्थालयं गच्छति। सीता फलम् आनेतुम् आपणं गच्छति। एवमेव वाक्यानि वदन्ति वा? सः श्लोकं पठितुं जानाति। सा लेखनीं क्रेतुम् आपणं गच्छति। उत्तमम्। बालकः प्रयत्नं कर्तुं न इच्छति। भवती वदतु। कृष्णः नवनीतं खादितुम् अन्यत् गृहम् इच्छति। पुनः वदतु। कृष्णः नवनीतं खादितुम् अन्यत् गृहं गच्छति। उत्तमम्। अहं शाटिकां धर्तुं न जानामि। सा सर्वत्र मुखं प्रदर्शयितुम् इच्छति। समीचीनम्। पिछले पाठों में आपने तुमुन प्रत्यांतों का प्रयोग जान ही लिया। अब आप जान गए होंगे कि जब हम तुमुन का प्रयोग करते हैं तब उसके पहले द्वितीय विभक्ति होती है। अत्र प्रथमवाक्ये पाठं पठितुम् इत्यत्र तुमुन्नन्तात् पूर्वं द्वितीया विभक्तेः एकवचनरूपम् अस्ति। एवमेव बहुवचनरूपम् अपि तुमुन्नन्तात् पूर्वं भवति। यथा सः पाठं पठितुं विद्यालयं गच्छति। सः पाठान् पठितुं विद्यालयं गच्छति। तथैव द्वितीयवाक्ये कथं भवति? क्रेतुम् आपणं गच्छति। तृतीयवाक्ये लेखान् लेखितुं लेखनीम् आनयति। तथैव ग्रन्थान् आनेतुं ग्रन्थालयं
गच्छति। पुस्तकानि क्रेतुं पुस्तकालयं गच्छति। वस्त्राणि प्रक्षालयितुं नदीं गच्छति। एतादृशानि वाक्यानि वदन्ति वा? भवान् वदतु। अहं पाठान् पठितुं प्रयत्नं करोमि। अहं श्लोकान् कण्ठस्थीकर्तुं न शक्नोमि। रामः वाक्यानि वक्तुम् उत्तिष्ठति। उत्तमम्। अहं प्रतिदिनं नूतनवस्त्राणि धर्तुम् इच्छामि। सः वस्त्राणि क्षालयितुं नैव इच्छति। अहं फलानि खादितुम् इच्छामि। सः ताडयितुं शिलाखण्डं स्वीकरोति। उत्तमम्। नटानां मुखानि द्रष्टुं जनाः धावन्ति। यन्त्राणि समीकर्तुं तन्त्रज्ञः आगतवान्। पात्राणि चोरयितुं सः प्रयत्नं करोति। समीचीनं। भवती वदतु। अहं नगराणि द्रष्टुम् इच्छामि। अहं गीतानि श्रोतुम् आकाशवाणीं प्रवर्तयामि। अहं पाठान् पठितुं गुरुसमीपं गच्छामि। उत्तमम्। गणेशः मोदकान् खादितुम् इच्छति। मोदकान् पुनः वदतु। गणेशः मोदकान् खादितुम् इच्छति। वानरः वृक्षान् आरोढुं शक्नोति। राधा शाटिकाः क्रेतुम् आपणं गच्छति। वैद्यः रोगान् निवारयितुम् इच्छति। रमेशः कथाः पठितुं पुस्तकम् आनयति। सीता हारान् क्रेतुम् आपणं गच्छति। अहं श्लोकान् गातुम् इच्छामि। इदानीम् एकं नूतनम् अंशं जानीमः। अहम् एकं चित्रं लिखामि। एतत् किम्? न, एषः सूर्यः। सूर्यं परितः किरणाः सन्ति। सूर्यं परितः के सन्ति? सूर्यं परितः किरणाः सन्ति। एषः चन्द्रः। एषः कः? सः चन्द्रः। चन्द्रं परितः किरणाः सन्ति। चन्द्रं परितः के सन्ति? चन्द्रं परितः किरणाः सन्ति। चन्द्रं परितः शीतलकिरणाः सन्ति। चन्द्रं परितः शीतलकिरणाः सन्ति। सूर्यं परितः किरणाः सन्ति। चन्द्रं परितः शीतलकिरणाः सन्ति। किरणाः कुत्र सन्ति? किरणाः सूर्यं परितः सन्ति। शीतलकिरणाः कुत्र सन्ति? किरणाः चन्द्रं परितः सन्ति। अत्र एकं चित्रम् अस्ति। चित्रे गणेशः अस्ति। गणेशं परितः दीपाः सन्ति। दीपाः कुत्र सन्ति? दीपाः गणेशं परितः सन्ति। गणेशं परितः के सन्ति? गणेशं परितः दीपाः सन्ति। कृष्णफलकम् अस्ति। कृष्णफलकं परितः आधारपट्टिका अस्ति। आधारपट्टिका कुत्र अस्ति? आधारपट्टिका कृष्णफलकं परितः अस्ति। कृष्णफलकं परितः का अस्ति? कृष्णफलकं परितः आधारपट्टिका अस्ति। तथैव गृहं परितः प्राकारः अस्ति। नगरं परितः वनम् अस्ति। मिष्टान्नं परितः पिपीलिकाः सन्ति। पुष्पं परितः भ्रमराः सन्ति। सूर्यं परितः किरणाः सन्ति। अत्र सूर्यं का विभक्तिः? द्वितीया विभक्तिः। चन्द्रं परितः शीतलकिरणाः सन्ति। चन्द्रं का विभक्तिः? द्वितीया विभक्तिः। तर्हि परितः इत्यस्मात् पूर्वं का विभक्तिः प्रयोक्तव्या? द्वितीया विभक्तिः प्रयोक्तव्या।
इदानीं परितः इत्यस्य प्रयोगं कृत्वा वाक्यानि वदन्तु। स्मरन्तु, परितः इत्यस्मात् पूर्वं द्वितीया विभक्तिः भवेत्। भवान् वदतु। गुरुं परितः छात्राः सन्ति। गृहं परितः वृक्षाः सन्ति। शालां परितः आपणाः सन्ति। उत्तमम्। व्याघ्रं परितः हरिणाः सन्ति। रजकं परितः मलिनवस्त्राणि सन्ति। बालकं परितः बहुबालिका सन्ति। भूमिं परितः वायुमण्डलम् अस्ति। समीचीनम्। नगरं परितः ग्रामाः सन्ति। कृष्णं परितः गोपिकाः सन्ति। शालां परितः उद्यानवनं सन्ति। पुनः वदतु। शालां परितः उद्यानम् अस्ति। भवती वदतु। नेतारं परितः जनाः सन्ति। वृक्षं परितः वानराः सन्ति। क्रीडाङ्गणं परितः प्रेक्षकाः सन्ति। उत्तमम्। देवं परितः भक्ताः सन्ति। क्रीडालुं परितः पत्रकाराः सन्ति। आहारं परितः मक्षिकाः सन्ति। द्वीपं परितः सागरः अस्ति। समीचीनम्। सरोवरं परितः मण्डूकाः सन्ति। देवालयं परितः गृहाणि सन्ति। तडागं परितः नारिकेलवृक्षाः सन्ति। इदानीं परितः इत्यस्य प्रयोगे द्वितीया विभक्तिः भवति इति वयं ज्ञातवन्तः। तादृशानि बहूनि वाक्यानि अपि उक्तवन्तः, परन्तु एकवचनवाक्यानि उक्तवन्तः। एवमेव बहुवचनवाक्यानि अपि भवन्ति। यथा नेतॄन् परितः जनाः सन्ति। गुरून् परितः शिष्याः सन्ति। दुर्जनान् परितः दुर्जनाः एव भवन्ति। एतादृशानि वाक्यानि वदन्ति वा? अस्तु, भवान् वदतु। गृहाणि परितः मार्गाः सन्ति। उत्तमम्। ग्रामान् परितः वनानि सन्ति। बहु समीचीनं। भवती वदतु। गुरून् परितः शिष्याः उपविशन्ति। शाटिकाः परितः महिलाः सन्ति। सङ्गीतवाद्यानि परितः गायकाः सन्ति। इदानीम् एकं सुभाषितं शृणुमः। उदयति यदि भानुः पश्चिमे दिग्विभागे प्रचलति यदि मेरुः शीततां याति वह्निः विकसति यदि पद्मं पर्वताग्रे शिलायां न भवति पुनरुक्तं भाषितं सज्जनानां न भवति पुनरुक्तं भाषितं सज्जनानाम् उदयति यदि भानुः पश्चिमे दिग्विभागे उदयति यदि भानुः प्रचलति यदि मेरुः शीततां याति वह्निः विकसति यदि पद्मं पर्वताग्रे शिलायां न भवति पुनरुक्तं भाषितं सज्जनानाम् एतस्मिन् सुभाषिते सज्जनानां वचनं कथं सुस्थिरं भवति इति वर्णितम् अस्ति। सूर्यः सर्वदा पूर्वदिशि उदयति, न कदापि पश्चिमदिशि। तथापि कदाचित् सः पश्चिमदिशि उदीयात्। मेरुः कदापि न प्रचलति, तथापि कदाचित् मेरुः अपि प्रचलेत्।
पद्मं सर्वदा सरोवरे विकसति, न कदापि पर्वताग्रे शिलायां, तथापि कदाचित् पद्मम् अपि पर्वताग्रे शिलायां विकसेत्, परंतु कदापि सज्जनानां वचनम् असत्यं नैव भवति। इस सुभाषित में सज्जनों की सत्यवादिता का वर्णन है। सूरज पश्चिम दिशा से उदित हो, मेरु पर्वत यदि भ्रमण करे, अग्नि भी यदि शीतल हो, पर्वत के ऊपर यदि कमल की उत्पत्ति हो, फिर भी सज्जन लोग जो भी बोलते हैं वो असत्य नहीं होता। इदानीम् अहम् एकां कथां वदामि, सर्वे सावधानेन शृण्वन्तु। हस्तिनापुरं परीक्षित राजः पालयति स्म। कस्यचित् मुनेः शापः एवम् आसीत् यत् इतः परं 7 दिनाभ्यन्तरे परीक्षित राजस्य मरणं भविष्यति इति। तस्मात् सः शुकमहर्षेः मुखात् भागवतकथां शृणोति स्म। 6 दिनानि व्यतीतानि। 7मे दिने सर्पदंशनेन स्वस्य मरणं भविष्यति एव इति सः जानाति स्म। मृत्युभयात् तस्य शरीरं कंपते स्म, मुखं च विवर्णम् आसीत्। परीक्षित राजस्य एतादृशीं दुरवस्थां दृष्ट्वा तस्य मृत्युभय निवारणार्थं शुकमहर्षिः अन्याम् एकां कथाम् उक्तवान्। कस्मिंश्चित् राज्ये कश्चन महाराजः आसीत्। सः मृगयार्थं वनं गतवान्। वने अटन् सः मार्गभ्रष्टः अभवत्। अतः गहनारण्ये किंकर्तव्यतामूढः सन् सः इतस्ततः अटनं कृतवान्। रात्रिः अभवत्, वृष्टिः अपि आरब्धा। कुत्रापि आश्रयः लभ्येत वा इति अन्विष्यन् सः वने किञ्चित् दूरं गतवान्। अकस्मात् अनतिदूरे एव तेन एकः प्रकाशः दृष्टः। सः तस्यां दिशि धावितवान्। तत्र एकः कुटीरः आसीत्। सः व्याधस्य कुटीरः आसीत्। कुटीरतः असह्यः दुर्गन्धः प्रसरति स्म। तथापि अनन्यगतिकः सन् महाराजः कुटीरं प्रविष्टवान्। तत्र एकः पंगुः व्याधः आसीत्। सः बहिः गन्तुं न शक्नोति। तस्मात् सः तत्रैव मलमूत्र विसर्जनं करोति स्म। आहारमपि तत्रैव खादति स्म। अतः पूर्णः कुटीरः दुर्गन्धयुक्तः मलिनः च आसीत्। महाराजः रात्रिनिवासार्थं व्याधम् अनुमतिं पृष्टवान्। कष्टेन व्याधः अनुमतिं दत्तवान्। प्रातःकालः अभवत्। अहो आश्चर्यम्, महाराजः गन्तुमेव न इच्छति। अत्रैव तिष्ठामि इति सः व्याधेन सह कलहम् अपि कृतवान्। इत्युक्त्वा शुकमहर्षिः परीक्षितराजं पृच्छति, किं तेन कृतम् उचितम् इति। सर्वथा अनुचितम् इत्युक्त्वा परीक्षितराजः पृच्छति, कः सः मूर्खः महाराजः इति। आत्मरूपी भवान् शरीररूपी कुटीरं त्यक्त्वा गन्तुं न इच्छति, एतत् अनुचितम् इति। आत्मरूपी भवान् मलमूत्रादियुक्तं शरीररूपी कुटीरं त्यक्त्वा गन्तुं न इच्छति, एतत् अनुचितम् इति। महाराजः कथायाः मर्म ज्ञातवान्, मरणभयं त्यक्तवान्। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।